इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्य वार्ताः। उत्तर प्रदेशस्य विधानसभा निर्वाचनस्य प्रथमे चरणे 61% यावत् मतदानम् अभवत्। अन्य चरणीय मतदानाय च प्रचाराभियानं तीव्रतां भजते। प्रधानमन्त्रिणा नरेन्द्र मोदिना उत्तर प्रदेश गोवा राज्ययोः जनसभाः सम्बोधिताः। सः उत्तराखण्डेऽपि नैर्वाचनिक सभां सम्बोधितवान्। प्रधानमन्त्री अद्य आभासीय माध्यमेन वन ओशन शिखर सम्मेलनं सम्बोधयिष्यति। निर्वाचनायोगेन मणिपुर विधानसभा निर्वाचनस्य उभयोः चरणयोः मतदानस्य तिथि परिवर्तिता। अपि च स्वास्थ्य मन्त्रालयः उक्तवान् यत् देशे संक्रमित जनानां दैनिकी आनुपातिकी संख्या निरन्तरतया अपचीयमाना अस्ति। प्रियाः श्रोतारः, कोरोना महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यद् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं च स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। उत्तरप्रदेशस्य विधानसभा निर्वाचनस्य प्रथमे चरणे 61% यावत् मतदानम् अभवत्। अन्य चरणीय मतदानाय च प्रचाराभियानं वरिवर्धितमस्ति। ह्यः उत्तरप्रदेश विधानसभा निर्वाचनस्य प्रथमे चरणे 58 निर्वाचनक्षेत्रेषु शान्तिपूर्णरीत्या मतदानम् अभवत्। एतानि 58 निर्वाचनक्षेत्राणि च प्रदेशस्य 11 मण्डलेभ्यः यथा श्यामली, प्रबुद्धनगर, मेरठ, हापुड, पंचशीलनगर, मुजफ्फरनगर, बागपत, गाजियाबाद, बुलंदशहर, अलीगढ़, आगरा, गौतमबुद्धनगर, मथुरा चेति आसन। 6 संध्यान्तं यावत् मतदानानि अजायन्। 370 महिलाः आहत्य 13.6% प्रत्याशिनः नैर्वाचनिक समराङ्गणे सन्नद्धाः आसन्। प्रायशः 18.2 लक्षोत्तर 2 कोटि मतदातारः आसन्। परं अर्धाधिकैव जनाः मतदानं कृतवन्तः। उत्तरप्रदेशे 7 चरणेषु निर्वाचनं भविष्यति। निर्वाचनायोगेन स्वतन्त्र, निष्पक्ष, पारदर्शी, कोविड रक्षोपाययुता च मतदान व्यवस्था आयोज्यते। प्रधानमन्त्रिणा नरेन्द्र मोदिना उत्तरप्रदेश गोवा राज्ययोः जनसभाः सम्बोधिताः। सः उत्तराखण्डेऽपि नैर्वाचनिक सभां सम्बोधितवान्। उत्तरप्रदेशाय विकासस्य आवश्यकता अस्ति, अत एव राज्ये संचालन शक्तिद्वययुतं प्रशासनम् आवश्यकमस्तीति उक्तवान् नरेन्द्र मोदी। सः द्वितीय चरणस्य मतदानाय प्रचारोपक्रमे सहारनपुरस्य नैर्वाचनिक सभां सम्बोधयन् ह्यः उक्तवान् यत् प्राक्तनानि प्रशासनानि केवलं नेतॄणां परिजनानां विकासाय सक्रियाः आसन्, परं योगिप्रशासनं समाजस्य प्रत्येकस्मै जनाय हितदानाय कार्यं करोति। भाजपेति दलाध्यक्षः जगतप्रकाश नड्डाश्च ह्यः सीतापुरजनपदे प्रचारम् अकरोत्। कांग्रेसदलस्य महासचिवा प्रियंका गांधी वाड्रा च रामपुरजनपदे दलस्य प्रत्याशीनां हितसाधनाय प्रचारं कृतवती। ह्य एव भाजपादलस्य प्रमुखनेता प्रधानमन्त्री च संध्यायाम् उत्तरी गोवायाः मापुसा क्षेत्रे जनसंकल्पसभां सम्बोधितवान्। प्रधानमन्त्री अद्य आभासीय माध्यमेन वन ओशन शिखर सम्मेलनं सम्बोधयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य मध्याह्ने एकेन दृश्यश्रव्य सन्देश माध्यमेन वन ओशन शिखर सम्मेलनस्य उच्चस्तरीयोपवेशनं सम्बोधयिष्यति। शिखर सम्मेलनमिमं जर्मनी, ब्रिटेन, दक्षिण कोरिया, जापान, कनाडा सहित नैकेषां देशानां राष्ट्राध्यक्षाः शासनाध्यक्षाश्च सम्बोधयिष्यन्ति। निर्वाचनायोगेन मणिपुर विधानसभा निर्वाचनस्य उभयोः चरणयोः मतदानस्य तिथिः परिवर्तिता। इतः परं प्रथमचरणस्य मतदानं फरवरी मासस्य 28 दिनांके, द्वितीय चरणस्य च मतदानं मार्च मासस्य 5 दिनांके भविष्यति। मणिपुरे नैर्वाचनिक सन्नद्धतां द्रष्टुं दलैकं तत्र आसीत्, तस्यैव संस्थितौ निर्णयोऽयं गृहीतः। स्वास्थ्य मन्त्रालयः उक्तवान् यत् देशे संक्रमित जनानां दैनिकी आनुपातिकी संख्या निरन्तरतया अपचीयमाना अस्ति। स्वास्थ्य मन्त्रालयस्य संयुक्त सचिवः लव अग्रवालः साम्प्रतिक सक्रिय प्रकरणानां संख्या 8 लक्षतः प्रायशः 10 सहस्रं न्यूना अस्ति इति उक्तवान्। इति वार्ताः।